बालाः नमस्ते मित्राणि सुपदा इति संस्कृतपाठ्यपुस्तकस्य पठनपाठनकालांशे भवतां स्वागतम् अद्य वयं नवमं पाठं पठिष्यामः वयं पूर्वपाठेषु ज्ञातवन्तः यत् त्रिषु लिङ्गेषु एकवचने द्विवचने कथं प्रयोगः करणीयः इति अस्मिन् पाठे वयम् अहम् आवां वयम् इत्येतेषां पदानां प्रयोगं पठिष्यामः नवमः पाठः अहम् आवां वयम् अहं छात्रः आवां छात्रौ वयं छात्राः अहं छात्रा आवां छात्रे वयं छात्राः अहं लिखामि आवां लिखावः वयं लिखामः अहं पठामि आवां पठावः वयं पठामः अधुना वयं कानिचित् अतिरिक्तक्रियापदानां साहाय्येन अधिकम् अभ्यासं कुर्मः अहं खादामि आवां खादावः वयं खादामः अहं गच्छामि आवां गच्छावः वयं गच्छामः अहं पिबामि आवां पिबावः वयं पिबामः अहं क्रीडामि आवां क्रीडावः वयं क्रीडामः अहं पश्यामि आवां पश्यावः वयं पश्यामः अहं नृत्यामि आवां नृत्यावः वयं नृत्यामः